नवमी कक्षायाः चतुर्थः पाठः आजादः चन्द्रशेखरः। राष्ट्रहितेऽनुरक्तानामात्मबलिं कर्तुं सहर्षमुद्यतानाम् अग्रगण्यः चन्द्रशेखरः भारतस्य स्वातन्त्र्येतिहासे सततमुल्लेखनीयः स्मरणीयश्च स्वतन्त्रतायाः मधुरं फलं भुञ्जानाः वयमधुना प्रकामं मोदामहे तदवृक्षारोपकास्तु त एवात्मबलिदायकास् तादृशाः वीराः एवासन् प्रातः स्मरणीयास्ते वीराः कदापि भारतीयैरस्माभिनैव नैव विस्मर्तुं शक्यन्ते तेषां विस्मृतिस्तु महती कृतघ्नता स्यात् तेष्वेव वीरेषु मूर्धन्यः परमस्वतन्त्रश्चन्द्रशेखरः आजीवनं स्वतन्त्र एव आसीत् सततं प्रयतमानैरपि आरक्षकैः तत्करे लौहशृङ्खला न पिनद्धा न निबद्धा न पिनद्धा मातृभूमि परिचायकः राणा प्रताप इव असावपि आत्मबलिदायको वीरः रक्तस्नातोऽपि स्वतन्त्र एवं स्वतंत्र है कि स्वतंत्रम स्वतंत्र एवं परिभ्रमण एवं नहीं एव होगा स्वतंत्र एव परिभ्रमण यहाँ एवं लिखा है किताब में, ये गलत है। प्राणान् त्यजत जीवितः सतैर् कथमपि न गृहीतः इस किताब में बहुत अशुद्ध है, इसमें तई लिखा है लेकिन तई ही होना चाहिए, ठीक है। जीवितः सह तैः कथमपि न गृहीतः जीवितः सतैः कथमपि न गृहीतः देशभक्तानामादर्शभूतस्य चन्द्रशेखरस्य जन्म
षडधिकैकोनविंशतिशततमे षडधिकैकोनविंशतिशततमे ख्रीष्टाब्दे जुलाई मासस्य त्रयोविंशतितमम्यां तारिकायां तम्यां तारिकायां मध्यप्रदेशस्य भावरा ग्रामे भवत्। तस्य जनकः श्री सीतारामः स्वकीयया धर्मपत्न्या जगरानी नामधेयया सह उन्नाव जनपदस्य बदरका ग्रामात् गत्वा तत्रैव न्यवसत्। सः तत्र अल्लीराजपुर राज्ये वृत्त्यर्थं कार्यमकार्षीत्। अष्टमुद्रात्मकं मासिकं वेतनं चालभत। वेतनं चालभत। अग्रे एकदा चंद्रशेखरः तस्यैवोद्यानस्य फलमेकं पितरमपृष्ट्वैव अत्रोटयत्। क्रोधाविष्टस्तज्जनकः सीतारामः प्रियं सुतमेकादशवर्षदेशीयं चंद्रशेखरं गृहान् निस्सारयामास। क्रोधाविष्टः जनकः अवोचत् गत्वा मालाकारं क्षमां याचस्व। परं स एवं कर्तुं नोद्यतः। कर्तुं मत बोलिए, कर्तुं। गृहान् निर्गत्य वर्षद्वयमितस्ततः सः प्रतिनगरं भ्रामं घोरं श्रमं कृत्वा जीविकां निरवहत्। दैववशात् सः बालकः वाराणसीमुपगम्य कस्याञ्चित् संस्कृतपाठशालायां संस्कृताध्ययनम् अकरोत्। एकदा कोऽपि दुष्टो युवा कामप्येकां भद्रयुवतीं पीडयन्
कामप्येकां भद्रयुवतीं पीडयन् चंद्रशेखरेण बलात् गृहीतः तं धराशायिनं कृत्वा तस्योरसि उपविष्टश्च चंद्रशेखरः तं तावन्मुमोच यावत् स चञ्चलो दुष्टः धृष्टः निर्लज्जो युवा तां युवतीं भगिनिकेति नाकथयत् क्षमायाचनाञ्च नाकरोत् यांच नहीं है याच है याचनांच ना करोत क्षमा याचनांच ना करोत याचना नहीं आता क्या क्षमा याचना तो क्षमा याचनांच ना करोत ना करोत अनया घटनया चंद्रशेखरस्य महती ख्यातिः जाता आचार्य नरेंद्र देवस्तेन प्रभावितः काशी विद्यापीठे तस्याध्ययन व्यवस्थां कृतवान् विद्यापीठे तस्याध्ययन व्यवस्थां कृतवान् यदा विद्यापीठस्यानेके छात्राः असहयोगान्दोलने सम्मिलिताः जाताः तदा जादोऽपि तत्र सम्मिलितः त्रिवर्णं ध्वजमादाय जयतु महात्मा गांधी जयतु भारत माता इति घोषयन् जयतु महात्मा गांधी जयतु भारत माता इति घोषयन् न्यायाधीशस्य सम्मुखमानीतः तदा स स्वकीयं नाम आजाद इति पितुर्नाम स्वाधीन इति गृहञ्च कारागारमवोचत् तदा क्रुद्धो न्यायाधीशः तस्मै 15 कषाघातदण्डमददात् 15 कषाघातदण्डमददात् तदापि सः जय जयकारं कृत्वा मनसि ब्रिटिश साम्राज्यमुन्मूलयितुं संकल्पमकरोत् ब्रिटिश साम्राज्यमुन्मूलयितुं संकल्पमकरोत् कषाघातेन पीड्यमानोऽपि
सः निश्चल एवासीत् सः निश्चल एवासीत् ततः बहिरागत्य ततः बहिरागत्य सः जनैरभिनन्दितः सः जनैरभिनन्दितः 22,920तमे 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 वर्षे यदा महात्मना गांधी महोदयेनान्दोलनं निवारितम् यदा महात्मना गांधी महोदयेनान्दोलनं निवारितम् तदा जादो दुःखितो जातः तदा जादो दुःखितो जातः यतो हिंस्रकान्दोलने तस्य निष्ठा नासीत् यतो हिंस्रकान्दोलने तस्य निष्ठा नासीत् हिंसक आंदोलन ठीक है हिंस्रकान्दोलने दैवात् आजादस्य परिचयः क्रांतिकारिणा प्रणवेश चटर्जी महोदयेन सह संजातः प्रणवेश चटर्जी महोदयेन सह संजातः अनेन प्रसिद्ध क्रांतिकारिणा मन्मथनाथ गुप्तेन साकं तस्य परिचयः कारितः आजादस्य सत्यनिष्ठामवलोक्य मन्मथनाथ गुप्तः क्रांतिकारी दलस्य सदस्यं तमकरोत् तदानीं क्रांतिकारी दलस्य नेता अमर बलिदाई रामप्रसाद बिस्मिलः आसीत् अल्पीयसैव समयेन आजादः केंद्रीय क्रांतिकारी दलस्य सदस्यो जातः गुलिका चालने लक्ष्य भेदने च तेन महत् कौशलमवाप्तम् अतः सः तस्मिन् दले अतीव समादृतः आसीत् स्मादृतः नहीं समादृतः आसीत् 25,920तमे वर्षे अगस्त मासस्य 9व्यां तारिकायां जायमाने काकोरी कांडे आजादेन सक्रिय भागो गृहीतः तस्मिन्नवसरे आजादं विहाय अन्ये बहवः सहयोगिनः निगडिताः अन्ये बहवः सहयोगिनः निगडिताः
शूलमारोपिताश्च शूलमारोपिताश्च तदानीं परमदुःखितोऽपि आजादः क्रान्तेर्विरतो न जातः तदानीं परमदुःखितोऽपि आजादः क्रान्तेर्विरतो न जातः प्रत्युत क्रान्तिकारी सेनायाः नायको जातः प्रत्युत क्रान्तिकारी सेनायाः नायको जातः तेनानेकानि कार्याणि कृतानि तेनानेकानि कार्याणि कृतानि अनेकेऽधिकारिणः आरक्षिणश्च हताः अनेकेऽधिकारिणः आरक्षिणश्च हतः आरक्षिणश्च लिखा हुआ है यस सर आरक्षिणश्च ठीक है लाला लाजपत रायस्य हंता प्रधानारक्षी लाला लाजपत रायस्य हन्ता प्रधानारक्षी प्रधानारक्षी सांडर्स सांडर्स नामधेयोऽपि नामधेयोऽपि आजादेन निहतः आजादेन निहतः एकोनत्रिंशदधिकैकोनविंशतिशततमे एकोनत्रिंशदधिकैकोनविंशतिशततमे वर्षे वर्षे अप्रैल मासस्य अष्टम्यां तारिकायाम् अप्रैल मासस्य अष्टम्यां तारिकायाम् आजादस्य परामर्शेनैव सरदार भगत सिंहः आजादस्य परामर्शेनैव सरदार भगत सिंहः बटुकेश्वर दत्तश्च विधानसभा भवने बम विस्फोटमकुरुताम् तस्मिन् समये चंद्रशेखरेऽपि विधानसभा भवनात् तस्मिन् समये चंद्रशेखरोऽपि विधानसभा भवनात् इसमें किताब में गड़बड़ है चंद्रशेखरेपि लिखा है लेकिन चंद्रशेखरोपि होना चाहिए ठीक है चंद्रशेखरोपि विधानसभा भवनात् चंद्रशेखरोऽपि विधानसभा भवनात् बहिः मोटरयानमादायोपस्थितः आसीत् बहिः मोटरयानमादायोपस्थितः आसीत् परं भगत सिंहः बटुकेश्वर दत्तस्य विधानसभा भवने एव आत्मसमर्पणं कृतवन्तौ भगत सिंहः बटुकेश्वर दत्तश्च विधानसभा भवने एव समर्पणं कृतवन्तौ पश्चात्तौ द्वावपि शूलमारोपितौ एवम् आजादस्य अनेके सहयोगिनः भगवती चरणसालिक राम प्रभृतयो मृताः सालिक राम प्रभृतयो मृताः अतः आजादश्चंद्रशेखरो नितरां खिन्नो जातः केंद्रीय क्रांतिकारी दलस्य सदस्ययोः यशपाल वीरभद्रयोः क्रांतिकारी दलस्य सदस्ययोः वीरभद्रयोः संदिग्धाचरणेन तु आजादो विक्षुब्धो भवत् संदिग्धाचरणेन तु आजादो विक्षुब्धो भवत् यदा दलस्य सदस्याः एव विश्वासघातिनो जाताः तदा तस्य दुःखानुभूतिः स्वाभाविकी एव आसीत् स्वाभाविकी एव आसीत् तदा सः स्वमार्गाद् विचलितो न जातः तदापि सः स्वमार्गाद् विचलितो न जातः
कर्णपुरस्य वीरभद्रत्रिपाठिनः कर्णपुरस्य वीरभद्रत्रिपाठिनः विश्वासघात एवाजादस्य कृते निष्ठकारको जातः। विश्वासघात एव आजादस्य कृते निष्ठकारको जातः। 31,920तमे वर्षे 31,920तमे वर्षे फरवरी मासस्य 27तमायां तारिकायां प्रातः 9 फरवरी मासस्य 27तमायां तारिकायां प्रातः 9 प्रयागस्य अल्फ्रेड नाम्नि उद्याने प्रयागस्य अल्फ्रेड नाम्नि उद्याने एकस्य वृक्षस्याधश्छायायाम् आजादः यशपालेन सुखदेवेन च समं वार्तालापं कुर्वन् आजादः यशपालेन सुखदेवेन च समं वार्तालापं कुर्वन् उपविष्टः आसीत्। तस्मिन्नेव समये गच्छन् वीरभद्रत्रिपाठी दृष्टः यशपालोऽपि उत्थाय चलितः आजादः सुखदेवराजेन सह वार्तालापं कुर्वन्नेवासीत्। आजादः सुखदेवराजेन सह वार्तालापं कुर्वन्नेवासीत्। तदा आरक्षिणः आगत्य परितो वरुद्धवन्तस्तम्। परितो वरुद्धवन्तस्तम् स्वकीयं सहयोगिनं कथञ्चित् ततः उद्यानात् निस्सार्य सहयोगिनं कथञ्चित् ततः उद्यानात् निस्सार्य आजादः पेस्तौल अस्त्रं संसाधितवान्। पिस्तौल अस्त्रं संसाधितवान्। तदा विपक्षतः गुलिकावृष्टिः जाता। विपक्षतः आरक्षिणां गुलिकावृष्टिं दर्शं आजादस्य मनः आकुलं नाभूत्। विपक्षतः आरक्षिणां गुलिकावृष्टिं दर्शं आजादस्य मनः आकुलं नाभूत्। आजादोऽपि स्वकीयेनास्त्रेणानेकान् स्वकीयेन अस्त्रेण अनेकान, यदि अलग अलग करके बोलेंगे तो विमुग्धान आहतांश्चाकरोत्। विमुग्धान आहतांश्चाकरोत्। यदास्त्रे एका गुलिकावशिष्टा आसीत् तदा तया स्वमेवाहन् एवमाजादश्चन्द्रशेखरो यशः शरीरेणामरतामभजत्। एवं विधा अमरबलिदायिनो देशाभिमानिनो देशसंरक्षकाः क्रान्तिकारिणो नवयुवानः प्रतिदिनं नोत्पद्यन्ते। तेषां जन्मयुगे कदाचिदेव भवति
तेषां जन्मयुगे कदाचिदेव जायते यतश्च एतादृशाः अमरयुवानः यतश्च एतादृशाः अमरयुवानः युगान्तरम् उपस्थापयितुम् एवोत्पद्यन्ते युगान्तरमुपस्थापयितुमेवोत्पद्यन्ते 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 मेवोत्पद्यन्ते मेवोत्पद्यन्ते एतेषामावश्यकतापि क्वाचित् की आवश्यकतापि क्वाचित् की एव भवति एवं विधाः आजादस्य चन्द्रशेखरस्य द्रष्टारः साक्षात्कर्तारः अद्यापि जीवन्ति ये आत्मानं पावनं मन्यन्ते भारतभूरपि धन्यैव यत्र एतादृशा आत्मबलिदायिनो शूराः स्वकीयेन जन्मना भूमिं पावनां कृतवन्तः शोणितेन सिञ्चितवन्तश्च स्वातन्त्र्यमाप्तु कामोऽयं क्रान्तिकारी दृढव्रतः जातो मरो बलेर्दानात् आजादश्चन्द्रशेखरः धन्यवाद।